अथ षष्ठोऽध्यायः धूम्रलोचनवध ऋषिरुवाच इत्याकर्ण्यवचो देव्या सदूतो मृषपूरिता समाचष्ट समागम्य दैत्यराजाय विस्तराल् तस्य दूतस्य तद्वाक्यमाकर्ण्यासुरराट्तता सक्रोधः प्राह दैत्यानामधिपं धूम्रलोचनं हे धूम्रलोचनाशुत्वं स्वसैन्यपरिवारिता तामानय बलादुष्टां केशागर्षणविह्वलां तल्परित्राणदः कश्चिद्यदिवोत्तिष्ठते परा सहन्दव्योमरो वापि यक्षो गन्धर्व एव वा ऋषिरुवाच तेनाज्ञप्तस्ततः शीघ्रं स दैत्यो धूम्रलोचना वृतः षष्ट्या सहस्राणामसुराणां द्रुतं ययौ स दृष्ट्वा तां ततो देवीं तुहिनाचलसंस्थितां जगादोच्चैः प्रयाहीति मूलं शुम्भनिशुम्भयोः न चेल्प्रीत्याद्य भवति मत्भर्तारमुपैष्यति ततो बलान्नयाम्यद्य केशाकर्षणविह्वलां श्रीदेव्युवाच दैत्येश्वरेण प्रहितो बलवान् बलसंवृता बलान्नयसि मामेवं ततः किं ते करोम्यहं ऋषिरुवाच इत्युक्तः सोऽभ्यधावत्तामसुरो धूम्रलोचना हुङ्गारेणैव तं भस्म सा चकाराम्बिका तथा अथ क्रुद्धं महासैन्यमसुराणां तथाम्बिका ववृषसायकैस्तीक्ष्णैस्तथा शक्तिपरश्वथैः ततो धुतसडः कोपाल् कृत्वा नादं सुभैरवं पपातासुरसेनायां सिंहो देव्या स्ववाहना कांश्चिल्करप्रहारेण दैत्यानास्येन चापरान् आक्रान्त्या चाधरेणान्यान् जघानसमहासुरान् केषाञ्जिल्पाडयामास नखैः कोष्ठानि केसरी तथा तलप्रहारेण शिरांसि कृतवान् पृथक् विच्छिन्नबाहुशिरसा कृतास्तेन तथा परे पपौ च रुधिरं कोष्ठादन्येषां धुतकेसरा क्षणेन तद्बलं सर्वं क्षयं नीतं महात्मना तेन केसरिणा देव्या वाहनेनातिगोपिनां श्रुत्वा तमसुरं देव्या निहतं धूम्रलोचनं बलञ्जक्षयितं गृल्स्नं देवी केसरिणा तथा चुकोपदैत्याधिपति शुम्भः प्रस्फुरिताधरा आज्ञापयामास च तौ चण्डमुण्डौ महासुरौ हे चण्ड हे मुण्ड बलैर्बहुभिः परिवारितौ तत्र गच्छत गत्वा च सा समानीयतां लघु केशेष्वाकृष्य बद्ध्वा वा यदि वः संशयो युधि तदा शेषायुधैः सर्वैरसुरैर्विनिहन्यतां तस्यां हतायां दुष्टायां सिंहे च विनिपातिते शीघ्रमागम्यतां बद्ध्वा गृहीत्वा तामथाम्बिकाम् इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवीमाहात्म्ये धूम्रलोचनवधो नाम षष्ठोऽध्यायः ॐ श्रीमहादेव्यै नमः।